राष्ट्रसेवन कार्यमेतत्। राष्ट्रसेवन कार्यमेतत्। देवपूजन कार्यमेव। देवपूजन कार्यमेव। भारताय हि कार्यकरणम्। भारताय हि कार्यकरणम्। नित्यजीवन भागभूतम्। नित्यजीवन भागभूतम्। नित्यजीवन भागभूतम्। नित्यजीवन भागभूतम्। धर्मरक्षण शिक्षणार्थम्। धर्मरक्षण शिक्षणार्थम्। दीनजनता सेवनार्थम्। दीनजनता सेवनार्थम्। दिव्य संस्कृति पोषणार्थम्। दिव्य संस्कृति पोषणार्थम्।